सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन गुरुः शिष्यान् अपृच्छत्, भवत्सु सम्भाषणं कर्तुं कति जनाः जानन्ति इति। वयं सर्वे सम्भाषणं जानीमः एव इति ससन्तोषम् उक्तवन्तः सर्वे शिष्याः। मूकादिभ्यः ऋते सर्वे मानवाः सम्भाषणे समर्थाः इति अहं जानामि एव। यत् वचनं कमपि न व्यथयेत्, यतः श्रोतॄणां मनः विकसेत्, यत् वचनं स्नेहादिसद्भाववृद्ध्यै स्यात्, यस्य श्रवणात् सद्व्यक्तित्वम् अभिव्यज्येत, तदेव वचनं नाम। तादृशानि एव वचनानि यस्य मुखात् सर्वदा निर्गच्छेयुः, सः एव सम्भाषणं जानाति इत्यर्थः। तादृशसामर्थ्यवान् अस्मासु कः अस्ति? गुरुणा पृष्टम्। कस्यापि मुखात् किमपि वचनं न निर्गतं। तदा आचार्यः एव पुनः अवदत्, वायोः भवन्ति विविधानि रूपाणि। अतिवेगवान्, अत्युग्रः, दुर्गन्धादियुक्तः वा वायुः केनापि न इष्यते। शीतलः सुगन्धः वायुः सर्वजनप्रियः भवति। एवमेव प्रातःकालीनः सायङ्कालीनः च आतपः सर्वदा प्रियः। उग्रः आतपः न कस्यापि प्रीत्यै। यः शान्ततया प्रवहति सः स्वच्छः नदीप्रवाहः सर्वैः अपि इष्यते। वेगवान् मलिनजलमयः नक्रादियुक्तः वा जलप्रवाहः कस्यापि न प्रियः। अतः अस्माकं वचनं मन्दमारुतः इव, कोमलातपः इव, निर्मलः स्वच्छः प्रवाहः इव, मृदुमधुरः ध्वनिः इव च हितावहः स्यात्। सर्वे शिष्याः आसक्त्या तदीयं कथनं श्रुतवन्तः आसन्। आचार्याः स्वस्य कथनम् अन्ववर्तयत्। उत्तमानि, प्रीतिपूर्वाणि, प्रभावजनकानि, निष्कपटानि वचनानि एव सर्वग्राह्याणि भवन्ति। अस्माकं वचनं श्रुत्वा जनाः अस्मासु प्रीतिम्, औदासीन्यभावं वा दर्शयन्ति। यस्य वचनानि मधुराणि तस्य एव वशे भवति लोकः इति।